अथ सप्तसप्ततितमः सर्गः। गते रामे प्रशान्तात्मा रामो दाशरथिर्धनुः वरुणाया प्रमेयाय ददौ हस्ते ससायकम्। अभिवाद्य ततो रामो वसिष्ठ प्रमुखान् ऋषीन् पितरं विह्वलं दृष्ट्वा प्रोवाच रघुनन्दनः। जामदग्न्यो गतो रामः प्रयातु चतुरंगिणी अयोध्याभिमुखी सेना त्वया नाथेन पालिता। संदिशस्व महाराज सेनां त्वच्छासने स्थितां शासनं कांक्षते सेना चातकालिर्जलं यथा। रामस्य वचनं श्रुत्वा राजा दशरथसुतं बाहुभ्यां संपरिष्वज्य मूर्ध्नि चाघ्राय राघवम्। गतो राम इति श्रुत्वा हृष्टः प्रमुदितो नृपः पुनर्जातं तदा मेने पुत्रमात्मानमेव च। चोदयामासतां सेनां जगामाशु ततः पुरीं पताकाध्वजिनीं रम्यां तुर्योद्घुष्टनिनादिताम्। राजपथां रम्यां प्रकीर्णकुसुमोत्करां राजप्रवेशसुमुखैः पौरैर्मङ्गलवादिभिः संपूर्णां प्राविशद्राजा जनौघैः समलंकृताम्। पौरैः प्रत्युद्गतो दूरं
भूमिश्च पुरवासिभिः पुत्रैरनुगतः श्रीमान् श्रीमद्भिश्च महायशाः प्रविवेश गृहं राजा हिमवत्सदृशं पुनः ननन्द सजनो राजा गृहे कामैः सुपूजितः कौसल्या च सुमित्रा च कैकेयी च सुमध्यमा वधू प्रतिग्रहे युक्ता याश्चान्या राजयोषितः ततः सीतां महाभागां ऊर्मिलां च यशस्विनीं कुशध्वजसुते चोभे जगृहुर्नृपपत्नयः मङ्गलालम्भनैश्चापि शोभिता क्षौमवाससः देवतायतनान्याशु सर्वास्ताः प्रत्यपूजयन् अभिवाद्याभिवाद्यांश्च सर्वा राजसुतास्तदा स्वं स्वं गृहमथासाद्य कुबेरभवनोपमम् गोभिर्धनैश्च धान्यैश्च तर्पयित्वा द्विजोत्तमान् रेमिरे मुदिताः सर्वाः भर्तृभिः सहितारहः कुमाराश्च महात्मानः वीर्येण प्रतिमा भुवि कृतदाराः कृतास्त्राश्च सधनाः स सुहृज्जनाः शुश्रूषमाणाः पितरम् वर्तयन्ति नरर्षभाः कस्यचित्त्वथ कालस्य राजा दशरथः सुतम् भरतं कैकेयी पुत्रम् अब्रवीद् रघुनन्दनः
कैकयराजस्य पुत्रो वसति पुत्रका त्वां नेतुमागतो वीरा युधाजिन्मातुलस्तव प्रार्थितस्तेन धर्मज्ञा मिथिलायामहं था ऋषिमध्ये तु तस्य त्वं प्रीतिं कर्तुमिहार्हसि श्रुत्वा दशरथस्यैतत् भरतः कैकेयी सुतः अभिवाद्य गुरुं रामं परिष्वज्य च लक्ष्मणं गमनायाभिचक्राम शत्रुघ्न सहितस्तदा आपृच्छ्य पितरं शूरो रामं चाक्लिष्टकारिणं मातृश्चापि नरश्रेष्ठः शत्रुघ्नसहितो ययौ गते तु भरते रामो लक्ष्मणश्च महाबलः पितरं देवसंकाशं पूजयामास तुस्तदा पितुराज्ञां पुरस्कृत्य पौरकार्याणि सर्वशः चकार रामो धर्मात्मा प्रियाणि च हितानि च मातृभ्यो मातृकार्याणि कृत्वा परमयन्त्रितः गुरूणां गुरुकार्याणि काले कालेन्ववैक्षत एवं दशरथः प्रीतो ब्राह्मणानैगमास्तथा रामस्य शीलवृत्तेन सर्वे विषयवासिनः तेषामतियशालोके रामः सत्यपराक्रमः स्वयं भूरिव भूतानां
बभूव गुणवत्तरः। रामस्तु सीतया सार्धं विजहार बहून् ऋतून् मनस्वी तद्गतस्तस्याः नित्यं हृदि समर्पितः। प्रिया तु सीतारामस्य दाराः पितृकृता इति गुणाद्रूपगुणाच्चापि प्रीतिर्भूयोऽभ्यवर्धता। तस्याश्च भर्ता द्विगुणम् हृदये परिवर्तते अन्तर्जातमपि व्यक्तम् आख्याति हृदयं हृदा। तस्य भूयो विशेषेण मैथिली जनकात्मजा देवताभिः समारूपे सीता श्रीरिव रूपिणी। तया स राजर्षिसुतोऽभिरामया समेयिवानुत्तमराजकन्यया अतीव रामशुशुभेऽभिरामया विभुश्रिया विष्णुरिवामरेश्वरः विभुश्रिया विष्णुरिवामरेश्वरः विभुश्रिया विष्णुरिवामरेश्वरः विष्णुरिवामरेश्वरः विष्णुरिवामरेश्वरः। इत्यार्षे श्रीमद्रामायणे वाल्मीकीय आदिकाव्ये चतुर्विंशत्सहस्रिकायां संहितायां बालकाण्डे सप्तसप्ततितमः सर्गः।